सुमतिबिरुज शुभ्रका सखाज सुखमयमन पुक्म द्रहजमह मेज झेयेज जा सदजमसदेजं श्रीसहाज भजेज अभ्रमं भंगरहितम मजडम विमल सदा आनंदतीर्थमु भजेतापत्रापहमं भवते यदनु भावात्येडमु कोपि वाग्मे जडमतिरपि जंतुर जायते प्राग्नमूलिहि सकलवचन चेतो देवता भारती सा मम वचसि निधत्तां सन्निधिं मानसे च मिथ्या सिद्धांत दुर्ध्वांत जय तीर्थ्यतरिभासता नो हृदंबरे अर्थिपों प्रत्यिगजेसरी व्यासतीर्थगुर्भूयादस्मदीष्टाथ सिद्धे पूज्याय राघवेश्राय सत्य धर्मरतायजता कल्पवृक्षा नमताधे नए तपस्वाध्याय शुश्रूषा ಕೃಷ್ಣ ಕೃಷ್ಣಪೂಜಾರತಂ ಮುನಿಂ ವಿಶ್ವೇಶಷ್ಟ ವಂದೇ ಪರಿವ್ರಾಟ್ ಶ್ರೀ ಗುರುಭ್ಯೋ ನಮಃ ಹರಿ ಓ ಪ್ರತಿವಸ ಮಧ್ವವಿಜಯ ವಾಯುಸ್ತುತಿ ಪಾರಾಯಣ ಮಾಡುವಂತೆ ಈ ಮಧ್ವಾಷ್ಟಕದ ಪಾರಾಯಣ ಅದು ಅವಶ್ಯ ನಡಿಬೇಕಾದದ್ದು ಈ ದೃಷ್ಟಿಯಲ್ಲಿ ಈಗ ಮಧ್ವಾಷ್ಟಕದ ಶ್ಲೋಕಗಳನ್ನು ಹೇಳಲಾಗುತ್ತೆ ಅದನ್ನು ಸಾವಧಾನವಾಗಿ ಗಮನಿಸಿ ಅಥ ಶ್ರೀ ತ್ರಿವಿಕ್ರಮ ಪಂಡಿತಾಚಾರ್ಯ ವಿರಚಿತ ಶ್ರೀಮಧ್ವಾಷ್ಟಕಂ अज्ञाननाशाय सतां जनानां कृतावताराय वसुन्धरायाम् मध्वाभिधानाय महामहिम्ने हतारिसङ्घाय नमो निलाय य स्वसिद्धान्तसरोजमद्धा विकासितं गोभिरलं विशुद्धैः दुस्तर्कनीहारकुलं च भिन्नम् तस्मै नमो मध्वदिवाकराय प्रपन्नतापप्रशमैकहेतुम् दुर्वादिवादीन्धनधूमकेतुम् निरन्तरं निर्जितमीनकेतुम् नमाम्यहं मध्वमुनिप्रकाण्डम् शान्तं महान्तं नतपातकान्तं कान्तं नितान्तं कलितागमान्तम् स्वान्तं नयन्तं त्रिपुरारिकान्तम् कान्तं श्रियो मध्वगुरुं नमामि पुन्नामनाम्ने मुरवैरिधाम्ने सम्पूर्णनाम्ने समधीतसाम्ने सङ्कीर्तिताधोक्षजपुण्यनाम्ने नमोऽस्तु मध्वायविमुक्तिनाम्ने सन्मानसंसज्जनताशरण्यं सन्मानसन्तोषितरामचन्द्रं सन्मानसौव्यक्तपदं प्रशान्तं प्रशांतं नमाम्यहं मध्वमुनि प्रकाशम् संस्तूयमानाय सतां समूहैः चन्द्रायमानाय चिदम्बुराशेः दीपायमानाय हरिं दिदृक्षोः अलं नमो मत् ध्वरीश्वराय गुणैकसिन्धुं गुरुपुङ्गवन्तं सदैकबन्धुं सकलाकलापम् मनोजबन्धोश्रितपादपद्मम् नमाम्यहं ध्वमुनिं वरेण्यम् मध्वाष्टकम् पुण्यमिदं त्रिसन्ध्यम् पठन्त्यलम् भक्तियुताजनाये तेषामभीष्टं वितनोति वायुः श्रीमध्वनामा गुरुपुङ्गवोऽयम् मधुकररूपकमानसमुदितं गुरुकुलतिलकश्रीमदानन्दतीर्थयोगिवरं सततं वन्दे श्रीमल्लिकुचवंश्येन मध्वाष्टकमुदीरितं श्रीमत्त्रिविक्रमाख्येन गुरुवनुग्रहकारकम् इति श्रीमत्कविकुलतिलक श्रीमत्त्रिविक्रमपण्डिताचार्यविरचितं श्रीमध्वाष्टकं सुसम्पूर्णं श्रीकृष्णार्पणमस्तु